ऐश्वर्य आदि वृद्ध्यर्थम सिद्ध्यर्थम श्री परसिद्धि विनायक स्वामी दिव्य अनुग्रह कटाक्ष फलसिद्धिरस्तु। అందరూ కూడా నుదుటిన బొట్లు లేవు మగవారికి ముందుగా కుంకుమ ధారణ చేయండి. సాఫ్ట్వేర్లు బొట్లు పెట్టుకోరండి. ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः आनश्चिन्मन्मोहतिस्वीरसादनं श्रीमहागणाधिपतये नमः। ओम श्री महागणाधिपतये नमः। कपिलाय नमः, गजकर्णकाय नमः, लंबोदराय नमः, नीलविघ्नराजाय नमः, गणाधिपाय नमः, सोमकेतुगणाध्यक्षाय नमः, बालचन्द्राय नमः, चतुर्थाय नमः, सूर्यकर्णाय नमः, नीलप्पाय नमः, स्कन्दमोदराय नमः, श्री महागणाधिपतये नमः। नमस्कारं स्मृति। ओम यशो राम रूपाभ्यां यानि तद्भमङ्गलं तयोः संस्मरणं संभवेदिमङ्गलं लाभं तेषां देवं तेषां गुणं तेषां परामः येषां देवः श्यामो प्रियस्तो जनार्दनः आपदामभक्तावं